संस्कृतज्ञेभ्यः संस्कृतविद्वद्वरेभ्यः शास्त्रज्ञेभ्यः शास्त्रार्जनार्थं दत्तजीवनेभ्यः संस्कृतेभ्यः प्राथमिकान् नमस्कारान् वितीर्य किञ्चित् अधुना भाषितुं प्रारभे। तमिळभाषायां वा तेलुगुभाषायां वा मलयाळभाषायां वा सरलतया भारतीयाः तत्तन्मातृभाषिणः स्फुटं वदन्ति। तत् प्राप्तुं महान् श्रमः कोऽपि न कार्यः, यतोहि आजाति शैशवज्ञानप्राप्तिपर्यन्तं गृहे सर्वे जनाः तां मातृभाषाम् उपयुज्यैव व्यवहरन्ति इति कृत्वा स्वतस्ताः भाषाः सिद्धा भवन्ति। परन्तु दैववशात् दैवस्य प्रातिकूल्येन आधुनिके काले संस्कृताख्याम् अस्मत्पुरातनीं भाषां प्राप्तुं महान् श्रमः परिश्रमः दीर्घः कालः अस्माभिः देयः तत्प्राप्त्यै। केचन महान्तः पितृस्थानीयाः स्वपुत्रस्य बाल्ये सर्वथा संस्कृते व्यवहरन्ति। तस्मात् तत्पुत्रः मातृभाषास्थाने संस्कृतमेव गणयति। एवम् अधुनापि एकः युवा संस्कृते प्रपाठितः इति वार्तामेकामहम् अपठम्। तन्निशम्य मत्सरग्रस्तोऽभवम्। तद्भवतु दैववशात् अस्माभिरपि संस्कृते प्रवेष्टुम् एकं मुखान्तरम् अलभ्यत। अनेकेऽधुना संस्कृतमहं जानामि इति वदन्ति, परन्तु सर्वैः मामप्यहं गणयामि अस्यां तथ्यां सर्वैः संस्कृते भाषितुं शक्यते वा? सारल्येन स्वचित्तकल्पितं वस्तु विना चिन्तां यथा मातृभाषायां वयम् अन्येभ्यः प्रकाशयामः तथैव संस्कृतेऽपि कर्तुं किं प्रभवामः? संस्कृतपठनस्य प्रथमं लक्षणं तु संस्कृते भाषणमेव। तत् कर्तुमेव यतमानाः स्मः, तथैव भविष्यामो आगामिन्यपि काले। इयं संस्कृतवाणी भारतीया। अस्मदीयेयं निधिः संस्कृतरूपा। कः स्वीयां निधिं स्वतः जहाति? केवलं मूढः एव। अस्माभिः मूढैर्न भवितव्यम्। वयं संस्कृते भाषितुं प्रयतेमहि। भाषायाः किं प्रामुख्यम्? एकदा मत्कलाशालायां मद्गुरवः एकस्यां कक्षायाम् अस्मान् छात्रान् अपृच्छन् यत्
मनुष्यैः अन्विष्य लब्धेषु वस्तुषु मुख्यतमं वस्तु किम् इति वयं सुदीर्घकालं विचिन्त्य विविधोत्तराण्ययच्छामः। अहं ज्ञानमिति इतरजन्तु चित्तस्थज्ञानातिरिक्तज्ञानं किमपि मनुष्यस्य चित्ते षष्ठी सिक्स्थ सेन्स् इति अन्येषां मृगाणां केवलं 5 ज्ञानविभागाः वर्तन्ते, परन्तु अस्माकं षष्ठं ज्ञानम् एकं वर्तते। तत् प्रयुज्यैव वयं अस्मत् बलवत्तरानपि जन्तून् विजित्य तां निहत्य वयम् इदानीं लोके प्रथमे स्थाने वयं तिष्ठामः। तत् षष्ठं ज्ञानम् एव मुख्यमिति अहमवदम्। तथा अन्यः कोऽपि जलपानमन्तरा सजीवा एव न भवेम इति अन्यः कोऽपि अवदत्। इत्येवं नानोत्तराणि दत्तानि तदानीं, परन्तु अस्माकं असमीचीनतया निगदितानि उत्तराणि करुणया कृपया आकर्ण्य गुरवः अन्ततः सरलतया किन्तु सत्यगर्भां वाचमेकाम् अवदीत् उत्तराय। मनुष्यैः कृतेषु अथवा मनुष्यैर्लब्धेषु दैवानुकूल्येन लब्धेषु वस्तुषु मुख्यतमे 2 वस्तूनि वर्तेते। तयोरेकम् अग्निः, अन्यत् अस्माकं वाक्, वर्णात्मिका वाक्। किमर्थं चेत् अग्निमुपयुज्यैव कठिनेषु मांसेषु वयं मार्दवम् अजनयामः। अग्निं प्रविश्यैव विपत्कारिणः अन्यान् मृगान् वयं अभाययामः। अग्निम् उपयुज्यैव रात्रौ निर्भया आस्म इत्येवम् अनेकानि कार्याणि। अग्नेः दृष्टेः पश्चादेव मनुष्याः अन्यान् जन्तून् विजेतुं प्रारभन्त इति निश्चप्रच। ततः वाक् च द्विविधा लोके, वर्णात्मिका, ध्वन्यात्मिका, वर्णात्मिका। ध्वन्यात्मिकेति यो रवः मृगैः कृतः, वातेन कृतः, वृष्ट्या कृतः, द्वयोः प्रस्तरयोः सङ्घर्षणे यो रवश्रुतः तादृगनर्थकः रवः ध्वन्यात्मकः। अनर्थकः इति अस्माभिस्तत्र न कोऽपि अर्थः अवगतः, परन्तु परस्परं अवश्यं भाषितव्यान् विषयान् मृगाः शब्दैरेव ते संविभजन्ति, परन्तु विभजन्ते
किन्तु मानवः शब्दः परमुखोत्पन्नशब्दस्तु स्फुटतया सार्थकः। अर्थ प्रतिदानाय एव अस्माकं वाक् कल्पितैव। तस्मात् कारणादेव इयम् अस्मदीया वाक् कल्पिता। अग्नेरपेक्षया इयं वाक् मुख्यतरा इत्यपि वक्तुम् अर्हामः। यतोहि सामान्यैः कपिभिः एकस्मिन् क्षणे एकस्मिन् सङ्घे 21संख्याकैरेव अथवा 21,100संख्याकैर्वा परिमितसंख्याकैरेव वानरैः एकस्मिन् सङ्घे परस्परं प्रहृतिं विना प्रवर्तितुं शक्यते इति वैज्ञानिकानाम् उक्तिः। परन्तु सार्थकीम् अर्थयुतां वाचमुपयुज्य वयम् अपरिमितसंख्याकाः एकत्र संगम्य चिन्तायाम् ऐक्येन सम्यक् विचार्य अन्यान् मृगान् वयं जग्मिम हन्मस्म। इतरान् मृगान् वयं अहन्म, इतरान् मृगान् अहन्म। अथवा बलवत्तरेभ्यः अस्मदतिशयितबलेभ्यः मृगेभ्यः ऐक्यविचारणैरेव वयम् आत्मनः आरक्षामः इति कृत्वा प्रप्रथमम् अन्यान् मृगान् अहन्म, तदनन्तरम् अन्यान् जनान्, तदनन्तरं जनौघान्, तदनन्तरं देशान् इत्येवं अस्माकं प्रहरणसन्ततिः विवर्धिता वाचः उपकृत्यैव। यतोहि परस्परप्रहरणमेव खलु मनुष्याणां प्रकृतिः इति वयं पश्यामः। इदानीमेव लोके द्वित्राण्युद्धानि सम्भवन्ति। वर्तमानानि इत्यर्थः। समुदायेपि एकस्य जनस्य उत्कृष्टपदप्राप्ते अन्यस्य जनस्य अधस्थानं प्रति नुदनमेव सर्वैः कार्यमिति मतं किल।
तद्भवतु। अग्निः वाक् च मुख्यतमे वस्तूनि। वाचि वैविध्यं लोकेऽधुना अनुभूयते। भारतीया एव भाषाः नैकाः 30 वर्तन्ते। लोके तु कति भाषाः? 30 इति अति न्यूनम्। अनेका भाषा भारतीया एव। लोके तु कति वर्तेरन् इति गणितुमेव न प्रभवामः। तावत् संख्याकाः वर्तन्ते भाषाः, परन्तु प्रप्रथमं जातासु भाषासु संस्कृतम् एकं। संस्कृतेन प्रथमया भाषयापि भवितुं शक्यते। संस्कृतं देववाणी इत्युच्यते। अतः तस्यां देववाण्यां व्यवहर्तुं वयं नूनं कृतभाग्याः। उत्तमान् गुरून् उपेतुं च। उपैतुं च इति कृत्वा संस्कृते भाषितुं प्रयतितव्यं मया विशेषतः। अतः संस्कृते व्यवहरामः, संस्कृते व्यवहर्तुं प्रयतामहे। ये जनाः आधुनिकेऽपि काले संस्कृतम् अभ्यस्तुं, संस्कृतशास्त्राभ्यासाय सम्पूर्णं जीवनम् अर्पयन्ति, तेभ्यः लौकिकस्य मम, अज्ञानिनो मम वन्दनानि प्रथमं देयानि।